भवत्याः प्रश्नः आसीत् अवग्रहचिह्नः द्विवारं यत्र दृश्यते तत्र कः अर्थः, अर्थस्य भेदः वा इति. अत्र लिखामि अहं एकवारं फाण्ट्. हा, किमस्ति तत्र देवनागरीलिप्यां उद्धरेत् धरेत् आत्मना मानम्. ईदृशमस्ति वा? आम् सम्यक्. उद्धरे दा दात्मानम्. तर्हि आम् आम् सन्धिच्छेदं आम् कृत्वा उद्धरेत् आत्मना आत्मानम्. आम् तर्हि अत्र आत्मनात्मानम् इत्यस्य सन्धिविच्छेदः कुर्मः चेत् किं भवति? तर्हि यथा भवती उक्ति तदेव लिखामि. एकनिमिषम्. आत्मानम् एतादृशम् अस्ति खलु पदम्, आम् उद्धरेदात्मनात्मानम् इति. अन्य अग्रे अपि अस्ति किन्तु एषः अस्ति षष्ठोऽध्यायस्य पञ्चमश्लोक पञ्चमश्लोकः. सर्वे द्रष्टुं शक्नुवन्ति. अत्र पदच्छेदः कः वा कुर्यात्? यबि महोदय करोतु कृपया. उद्धरेत् तकार उद्धरेत् आत्मना आत्मना आत्मानम् आत्मानम्. उत्तमं. तर्हि अत्र कः सन्धिः? अत्र जलां दृश्यन्ते. जलां जश्वन्ते, तकारस्य स्थाने दकारः. अत्र कः सन्धिः? पूर्व forget the name. चिन्ता मास्तु. आम्, अन्यः साहाय्यं करोति वा? आनन्दमहोदय. पूर्वरूपसन्धि. अस्ति वा? पूर्वरूपसन्धि. सर्वे पूर्वरूपिति वदन्ति. अन्यः कोऽपि किमपि अन्यत् वक्तुम् इच्छति वा इति प्रश्नः इति एकः. अन्यत् आनन्द महोदय अस्ति वा म्यूट् मध्ये? अस्ति एव भाति किन्तु प्रायः म्यूट् मध्ये भवेत्. हा, अस्तु. तर्हि अत्र किं भवति? अत्र पूर्वपदस्य अन्ते कः वर्णः? आकारः. आकारः. अनन्तरं परपदस्य आकारः आकारः किं भवति? आकारः एव. हा, कः सन्धिः तर्हि? सवर्ण दीर्घ सन्धिः. तर्हि अत्र किमर्थं भ्रमः भवति इत्युक्ते अत्र अत्रापि आकारः, अत्रापि आकारः, द्वौ अपि दीर्घौ. तर्हि तदानीमपि सन्धेः निमित्तानि तु यथा अस्माभिः पठितानि तावदेव. एते सवर्णाः, तयोः मेलनेन द्वयोः स्थाने एकमेव दीर्घ आकारः. स्पष्टम्? तर्हि अत्र किं भवति? द्वयोः स्थाने एकमेव आकारः भूत्वा अत्र आकारस्य लोपः भवति. एकस्य आकारः, कस्य आकारस्य लोपः इति न वक्तुं शक्नुमः. आकारस्य लोपः इति नास्ति, वस्तुतया अत्र द्वयोः आकारयोः स्थाने एकमेव आकारादेशः. तर्हि मिलित्वा किं भवति? एकः आत्मनात्मानम् इति रूपम्. आम्. तर्हि अत्र अस्माकम् अवगमनार्थे मध्ये एतादृशं किमपि स्थापयितुं शक्नुमः. व्याकरणशास्त्ररीत्या तस्य किमपि आवश्यकता नास्ति. ओ अस्तु. अत्र पूर्वम् अन्यः एकः आकारः आसीत् इति बोधनाय अत्र अवग्रहचिह्नस्य स्थापना विकल्पेन. तत्रापि विकल्पेन इत्युक्ते यथा पाणिनि अष्टाध्याय्याम् अन्यतरस्यां वा इति उक्तमस्ति, तादृशं किमपि नास्ति. व्यवहारे सामान्यतया विकल्पः यदा वयं वदामः तादृश एव एषः विकल्पः. स्पष्टं वा?
आम आम महोदय आम तथैव अन्यत्रापि हा अन्य प्रश्न अन्य प्रश्न अस्ति वा कोऽपि अस्तु तर्हि अग्रे सरेम अग्रे गृहपाठस्य विषये केऽपि प्रश्नाः क्षम्यतां महोदय तत्र अपि अवग्रहचिह्नस्य यदि वयं पठामः तस्मिन् समये अवग्रहचिह्नस्य किमपि शब्दः न करणीयं किल न करणीयं न करणीयं किमर्थं न करणीयं तत्र कति वर्णाः सन्ति एतादृशं श्लोकः खलु उद्धरेत् आत्मनात्मानं नात्मानम् अवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव परात्मनः इति पूर्णः श्लोकः अनुष्टुप् छन्दः अत्र कति वर्णाः सन्ति वर्णः इत्युक्ते अत्र छन्ददृष्ट्या न तु अनुपूर्व्यां यथा वदामः तथा अत्र उ इति एकः वर्णः उद् इति एकः वर्णः उद् इति एकमेव वर्णः ध इति द्वितीयः रे तृतीयः दा चतुर्थः दात् दात् चतुर्थः म पञ्चमः नात् षष्ठः मा सप्तमः नम् अष्टमः स्पष्टं वा उद् ध रे दा दात् म नात् मा नम् एते अष्टवर्णाः तस्मात् एव अनुष्टुप् छन्दः तथैव अत्र वदतु द्वितीयपादे किं भवति नात् नम् किमर्थं भवति मकारस्य अनन्तरं तु स्वरः अस्ति खलु संयुक्तवर्णः यत्र अस्ति यत्र संयुक्तवर्णः अस्ति तत्र संयुक्ताक्षरे ये वर्णाः सन्ति तस्मिन् प्रसङ्गे एव प्रथमस्य वर्णस्य स्थापना पूर्वस्य वर्णेन सह यथा अत्र नात् मा अस्ति अत्र नात् इति एकः मा इति पूर्णतया तस्य उच्चारणं भवति न इत्यस्य पूर्णतया उच्चारणं भवति अग्रे जयकृष्णमहोदय वदतु मा वा सा जयकृष्णमहोदय येत् येत् आहत्य कति वर्णाः प्रथमः नात् द्वितीयः तृतीयः नात् चतुर्थः पञ्चमः षष्ठः सप्तमः अष्टमः षष्ठः सप्तमः अष्टमः मिलित् आहत्य अष्ट अत्र तदेव अत्रापि अष्टैव यदि मध्ये अवग्रहचिह्नस्य स्थापना कुर्मः चेत् अस्त एव न तिष्ठन्ति खलु तर्हि उच्चारणे क्लेशः छन्दो भङ्गः अस्तु छन्दो भङ्गः अष्टवर्णः एव एके पादे प्रत्येकं पादे अष्टवर्णः एव अनुष्टुप् छन्दसि तत्रापि लघुगुरुस्यपि चर्चा भवति भिन्ना चर्चा प्रायः अहं पूर्वम् उक्तवान् तस्य विषये प्रायः एकवारम् उक्तवान् यदि भवन्तः इच्छन्ति चेत् पुनरेकवारं द्रष्टुं शक्नुमः भविष्यत्काले कदापि किन्तु अष्टवर्णाः तु भवन्ति सर्वत्र अनुष्टुप् छन्दस्यपि प्रकाराः सन्ति लघुगुरुत्वस्य भेदः भवति तत्रापि परन्तु एकः नियमः तु समानमेव सर्वत्र अनुष्टुप् छन्दसि तत् किम् इत्युक्ते प्रत्येकं पादे अष्टवर्णाः एव तत्र कोऽपि भेदः नास्ति स्पष्टम् तेनैव एतस्य पठनं भवितुम् अर्हति छन्दसि भवती एव एकवारं करोतु एतस्य
उद्धरेदात्मनात्मानं श्लोकस्य पठनं श्लोकस्य पठनं यथा गीता गीताकक्षायां पठति भवति उद्धरेतात्मनात्मानं नात्मानं अवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः उत्तमं तर्हि एका तत्रापि सूचना दातुं शक्नोमि अत्र अपि उच्चारणकाले सन्धिः न करणीया वर्णमेलनमपि अत्र भवति तस्यापि उच्चारणं यथा लिखितं तथैव उद्धरेदात्मनात्मानं नात्मानमवसादयेत् तत्र नात्मानम् अवसादयेत् इत्यपि न करणीया ओ अस्तु न न न यथा लिखितं तथैव पठनं तावदस्ति चेत् अत्र अवग्रहचिह्नस्य तु ग्रहणं भवितुमेव नार्हति स्पष्टम् तर्हि अन्य प्रश्नः नो चेत् गृहपाठस्य विषये कस्य सन्देहे पठनम् अभवत् अध्ययनम् अभवत् छत्वसन्देहे खलु महोदय एकः प्रश्नः अस्ति षष्ठोटि इति अटि इत्युक्ते अकारः ह्रस्व अकारः एव तस्य अटि इति अस्माभिः लिखितमस्ति षष्ठोटि अटि कः प्रश्नः तत्र अटि इत्युक्ते ह्रस्व अकार एव सूचयति वा अस्तु हा उत्तमप्रश्नः अत्र अटि इत्यनेन ह्रस्वकारस्य एव सूचितं वा इति तर्हि अत्र अटि इत्यस्य का विभक्तिः सप्तमी सप्तमी तस्य प्रथमाविभक्तिरूपं किं प्रत्याहारस्य अट् अट् इत्यत्र के के अन्तर्भूताः अकारः अयुन् लृक् एयोन् तर्हि यथा लिखितं लिखामि वा एयोन् अयौच् हयवर हयवर एते वर्णाः सम्यक् तर्हि अत्र प्रत्याहारे ये वर्णान्तर्भूता भूताः ते प्रतिनिधित्वेन इत्युक्ते अत्र यद्यपि अ एव अस्ति प्रत्याहारे अत्र अवर्णेन अकारस्य अष्टादशभेदाः अन्तर्भूताः सूचिताः तथैव इकारस्य उकारस्य ये भेदाः सन्ति ते सर्वे कस्य अष्टादशभेदाः कस्य द्वादश षोडशभेदाः न द्वादशभेदः एव द्वादशभेदाः यथा लकारस्य एतत्तु सर्वं भवन्तः जानन्ति खलु तर्हि अ इत्यनेन आ ह्रस्वदीर्घप्लुतः तथैव उदात्तस्वरित अनुदात्तः अनुनासिक अननुनासिक सर्वे भेदाः अत्र अन्तर्भूताः स्पष्टम् अन्य प्रश्न गृहपाठमपि कृतं वा सर्वैः तर्हि अग्रे सरेमे वा तर्हि अग्रिमः सन्धिः यथा अस्माकं पुस्तके दत्तमस्ति तस्यैव अध्ययनं कुर्मः सत्त्वसन्धिः इति तस्य नाम सत्त्वसन्धिः तस्य विषये सूत्रमस्ति नश्चव्यप्रशान् नश्चव्यप्रशान् सूत्रसङ्ख्या अस्ति अष्टमध्यायस्य तृतीयपादस्य सप्तमः श्लोकः सूत्रं सप्तमं सूत्रं
हा तर्हि तस्य अनुवृत्तिसहितसूत्रं किम् अस्ति इति द्रक्ष्यामः. तस्मात् पूर्वम् एतस्य पदच्छेदः करोतु कृपया. कः करोति अत्र? गुरुमहोदय करोतु. अन्ये के आगतवन्तः वा? नास्ति, वदतु महोदय. नः नः छव्य छव य छ छ छव्य प्रश प्रशान प्रशान इति भवितुम् अर्हति. उत्तमं. तर्हि अत्र किं भवति, यद्यपि प्रायः भवान् न पठितवान् एतत् सूत्रं पूर्वं कुत्रापि, अत्र यण्सन्धिः अभवत्. यदि अत्र यण्सन्धिः अभवत् इति चिन्तयामः चेत् पृथक् रूपाणि कानि, पृथक् रूपे के? इकार अकार तत्र भवति. तर्हि प्रथमपदं किं? छवि. छवि अप्रश्नान् अप्रशान् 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 आम् तथैव. नः छवि अप्रशान् इत्येव पदत्रयं. नः छवि अप्रशान् तथा भवान् एव सन्धिः, कः सन्धिः अभवत् तस्यापि निरूपणं करोतु. अत्र किमर्थम् अत्र नः छवि इति पृथक् रूपेण उक्तवान् भवान्? तत्र शकारस्य लोपः भवति विसर्गकारणे, करणात् रिवर्स् प्रक्रिया, विरुद्धप्रक्रिया. हा तर्हि अत्र आरम्भे तु एते पदे नः छवि न छवि, अत्र विसर्गस्य स्थाने स्थाने शकारः भवति. शकार इति वक्तुं शक्नुमः, यद्यपि यथा यतोहि अस्माभिः विसर्गसन्धेः अध्ययनं न कृतम् एतावत् पर्यन्तं सूत्रदृष्ट्या. तर्हि वस्तुतः किं भवति, अत्र विसर्गस्य स्थाने शकार एव नास्ति, अत्र विसर्गस्य स्थाने आरम्भे सकारः अस्ति. तस्य न न न तस्य शकारः एव भवति अन्ततो गत्वा. इण्टर्मिटेण्ट् स्टेज् मध्ये सकारः भवति तत्र. सत्यं सत्यं. अनन्तरं तत्र रकारः आगच्छति, रकारस्य स्थाने सकारः आगच्छति. अनन्तरं सकारस्य श्चुत्वं भवति, स्तोःश्चुनाश्चुः इत्यनेन. अत्र आरम्भे सकारः अस्ति, मध्ये एकवारं रकारः आगच्छति, पुनरेकवारं सकारः आगच्छति. वदामि तस्य विषये विसर्गसन्धेः यदा अध्ययनं कुर्मः तस्मिन् अवसरे. किन्तु अत्र विसर्गस्य स्थाने पूर्वं सकारः आसीत् इति चिन्तयतु. सकारः यदि अत्र सकारः अस्ति चेत् कीदृशी कः सन्धिः? सकारः अस्ति चेत् एतादृशी परिस्थितिः. नस् छवि किं भवति अत्र? खरीच भवति, खरीच भवति. खरीच कदा भवति? खर् खर् प्रत्याहारे वर्णः अनन्तरम् अस्ति. अनन्तरम् अस्ति. आम् आम् आम्. छ छकार तत्र नास्ति. अस्ति, खरि अस्ति, सत्यं. तर्हि खरीच इत्यनेन सूत्रेण किम् उक्तम् अस्ति? सकारस्य परिवर्तनं तस्य समानार्थं शब्दः तत्र भवति. छ शब्दस्य छ वर्णस्य पूर्वं चर्त्वं भवति. खरि खरि इत्यनेन जलां चर् जलां चर् भवति खरिपरे. नो अन्यथा जलां जशोन्ते इत्येव भवति.
महोदय संधि पुस्तके चकारः अस्ति न तो चकारः कुत्र संधि पुस्तके अत्र छवि इत्यस्मिन् स्थाने च चकारः प्रथममेव नश्चव्य च चकारः भवान् लिखितवान् तत्र चकारः अस्ति न न न चकारः न भवितुम् अर्हति चकारैव अत्र एतस्य स्थाने वा आम् महोदय कुत्र कस्मिन् पुटे छत्वसन्धि यत्र दत्तमस्ति तत्रैव आमामां तत्र उट्टङ्कणदोषः नास्ति नास्ति तत्र छ एव भवेत् अत्र पश्यतु खलु कुत्रापि एकवारं द्रक्ष्यामि अष्टाध्यायमपि द्रष्टुं शक्नुमः 817 817 एव वा 837 नश्चव्य प्रशान् मुद्रणदोषः तत्र चकार एव चकार अस्तु तर्हि अत्र जलां चर् खरिपरे इति भवितुम् अर्हति परन्तु तस्य पूर्वमेव स्तोश्चुनाश्चुः भवति किमर्थम् इत्युक्ते अत्र खरि च इत्यस्य कः क्रमः 8455 स्तोश्चुनाश्चुः 8440 तर्हि अत्र आरम्भे स्तोश्चुनाश्चुः एव तस्य कार्यं करोति स्तोश्चुनाश्चुः इत्यस्य प्रसक्तिः अस्ति वा नास्ति अत्र गुरुमहोदय तत्र सकारः अस्ति आम् प्रसक्तिः अस्ति श्चुः अत्र च वर्गः छकारः च वर्गस्य द्वितीयसदस्यः च छ तर्हि अत्र छकारः श्चुः इत्यत्र अन्तर्भूतः अत्र सकारः स्तुः इत्यत्र अन्तर्भूतः तर्हि श्चुना प्रभावे स्तोः श्चुः भवति हा तर्हि सकारस्य अन्तरतमः श्चुः मध्ये कः वर्णः शकारः यत्र स्तुः देवनागर्यां लिखामः स्तुः अस्ति तस्य श्चुः तर्हि सकारस्य स्थाने शकारः स श तर्हि अत्र सकारस्य स्थाने शकारः भवति स्पष्टं वा तर्हि अत्र सकारः किमर्थम् अस्ति तस्य विषये विसर्गसन्धिः यदा पठिष्यामः तदा वक्ष्यामि अस्तु अत्र अत्र कः सन्धिः यण् सन्धिः भवति तत्र इकारः अकारः सूत्रं किं सूत्रं किम् इको विणचि इको विणचि एतस्य विषये तु वयं सर्वे जानीमः एव स्पष्टं तर्हि पदच्छेदं कृत्वा अत्र पदत्रयं प्राप्स्यते प्राप्यते अस्माभिः पदच्छेदं कृत्वा एतस्य सूत्रस्य एतस्मात् सूत्रात् पदत्रयं प्राप्यते तर्हि अत्र अनुवृत्तिसहितसूत्रं नः इति पदस्य इत्यस्य अधिकारः रु इति अपि अस्ति अं परे छवि संहितायाम् अप्रशान् इति अनुवृत्तिसहितसूत्रं पदस्य अधिकारः अस्ति एतत् वयं जानीमः तस्य विषये प्रायः कोऽपि क्लेशः न भवेत् पदस्य अनुवृत्तिः तथैव अत्र अं परे न तु अपरे अं परे छवि संहितायां संहितायाम् इत्यपि अस्ति एतदपि जानीमः वयम् अनन्तरम् अप्रशान् इति किमपि पदमस्ति इत्यस्य चिन्ता मास्तु अप्रशान् इत्युक्ते यत्र प्रशान् पदमस्ति
तस्मिन् प्रसंगे एतस्य सूत्रस्य प्रसक्तिः नास्ति इत्येव. अत्र मुख्यपदे स्तः नः छवि इत्येव. अत्र मुख्यपदे नः छवि इत्येते. अप्रशान् इत्यनेन यदि प्रशान् पदमस्ति तस्य अन्ते अपि नकारः अस्ति तस्मिन् प्रसंगे एतस्य सूत्रस्य प्रसक्तिः नास्ति. यथा न पदान्तात् टोर्णाम् इति अस्माभिः पठितं खलु पूर्वं. न पदान्तात् टोः अनाम, नाम पदम् अस्ति चेत् एतस्य सूत्रस्य प्रसक्तिः नास्ति इति पठितं, स्मरति वा सर्वे? न पदान्तात् टोर्णाम् पदान्तात् एतादृशं सूत्रं परन्ति सर्वे. स्तोः स्तु नास्तुः अस्मिन् प्रसङ्गे पदान्तात् टुः अस्ति चेत् तस्य स्तु नास्तुः इत्यस्य कार्यं न भवति. यथा भवती पूर्वम् एकः प्रश्नः पृष्टवती, कः प्रश्नः? सः विराड् नमति, स्मरति वा भवती विद्यामहोदय? ओ अहमेव वा? हा भवती एव पृष्टवती. तत्र विराड् नमति इति रूपं भवति, परन्तु गीता प्रवेशे प्रवेशे उत्तरे विराड् नमति इति दत्तमस्ति नकारस्य द्विवारम्. आम् महोदय. अत्र किं भवत्? विराड् नमति इत्येव समीचीनं. तत्र नकारस्य अनन्तरं नकारः न आगच्छति. न आगच्छति, अस्तु. किमर्थं न पदान्तात् टोर्णाम्? एतस्मात् सूत्रात् कारणात्. अस्तु अस्तु. अत्र विराड् भवति दोष दोष अहं पृष्टवान् एषः प्रश्नः अन्यान् अपि भारतदेशे ये पण्डिताः सन्ति तान्. तत्र विराड् नमति इत्येव समीचीनम् इति उक्तम् अस्ति. तर्हि अत्र किं भवति, विराड् इत्यस्य यरः अनुनासिके अनुनासिके यरः अनुनासिकः अनुनासिके परे, अत्र अनुनासिकः न इति तस्मात् कारणात् डकारस्य स्थाने णकारः मूर्धन्यणकारः आगच्छति. तस्मात् अनन्तरं प्रश्नः उदेति, अत्र स्टुनास्तु इति भवितुम् अर्हति वा? एषः णकारः अत्र विराड् नमति इति प्राथमिकरूपम् इति सर्वे पश्यन्तु. अस्माभिः एषः प्रश्नः पूर्वमेव चर्चितः अस्ति, तस्मात् कारणात् वदामि. अत्र कस्य सन्धेः प्रसक्तिः अत्र? यरः यरो नूनासिके नु नासिको वा. एतस्य सूत्रस्य प्रसक्तिः. एतत् सूत्रं किं वदति? यरः स्थाने अनुनासिके परे अनुनासिकः आदेशः. आदेशः स्पष्टम्? अनुनासिकः आदेशः अनुनासिके परे. यर् प्रत्याहारे के वर्णः? यवर. तथा न, तथा यर् प्रत्याहारे के वर्णः? सर्वाणि व्यञ्जनानि. दृश्यते वा जयकृष्णमहोदयस्य पुत्र्या कृतम् अस्ति यत् कार्यम्? अत्र य इत्यत्र आरभ्य र पर्यन्तं किं भवति? य इत्यत्र आरभ्य र पर्यन्तं हकारं विहाय सर्वाणि व्यञ्जनानि. यर् अन्तिमः र
आरम्भे यः यकारः अस्ति सः अत्र अस्ति यर् इत्यत्र. स्पष्टं? तर्हि यरः अनुनासिके परे अनुनासिकः आदेशः. अत्र डकारः यर् प्रत्याहारे अस्ति वा नास्ति? अस्ति एव. अत्र नकारः अनुनासिकः अस्ति वा नास्ति? तर्हि तस्मात् कारणात् एतस्य डकारस्य स्थाने कः आदेशः? अनुनासिक आदेशः. तर्हि ड इत्यत्र अस्ति, तस्य अनुनासिकसदृशः कः वर्णः? णकारः, मूर्धन्यणकारः. तस्मात् कारणात् किं भवति अत्र? विराण् नमति इति रूपम्. स्पष्टम्? अत्र प्रश्नः उदेति, अत्र कीदृशी स्थितिः? एषः नकारः स्टु मध्ये अस्ति, स्टुना स्टुः इति भवितुमर्हति वा न इति प्रश्नः. स्टुना स्टुः कदा स्तोः? स्पष्टम्? एषः नकारः स्तोः स्तुः मध्ये अस्ति, नकारः तथ दधन. एषः णकारः मूर्धन्यणकारः ट वर्गस्य सदस्यः. सत्यं? तर्हि हा, स्टुनास् प्रभावेन दन्त्यनकारस्य मूर्धन्यणकारः भवति वा इति प्रश्नः. विराण् नमति, हा नमति इति भूत्वा अन्तिमरूपः किं भवितुमर्हति? विराण् नमति इति. गीताप्रवेशे षट्त्रिंशत्तमे पुटे प्रायः भवती दर्शितवती, तत्र अस्ति एषः अभ्यासः. तस्मिन्नेव पुस्तके अन्ते ये यानि उत्तराणि दत्तानि तत्र विराण् नमति इति एकं रूपम् अस्ति. अत्र यरोनु नासिकेनो नासिको वा इति वा इत्यनेन विकल्पः सूचितः. तर्हि तेन किं भवति? एकस्मिन् पक्षे एतदेव अन्तिमं रूपं, विराट् नमति. एतादृशम् एकस्मिन् पक्षे. अन्यस्मिन् पक्षे अनुनासिक आदेशः. अत्र अस्यां प्रक्रियायाम् अग्रे गत्वा स्तोः स्टुनास्तुः एतेन सूत्रेण एतस्य दन्त्यनकारस्य मूर्धन्यणकारः भवति वा इति प्रश्नः. तस्मिन् प्रसङ्गे न पदान्तोरणाम् इति सूत्रं किं वदति? न पदान्तात् टोः अनाम्, पदान्तात् टोः स्टुनास्तुः न भवति इत्येव बाधा अपवादसूत्रं, बाधा भवति एतेन सूत्रेण. तर्हि अत्र यः णकारः अस्ति अत्र, सः ट वर्गस्य सदस्यः कुत्र अस्ति? पदान्तात्. तस्मात् कारणात् अत्र किमपि प्रक्रिया न भवति, एतेन एतादृशं रूपं न भवति, अत्र नकार एव तिष्ठति इत्येव. विराण् नमति नमति. स्पष्टम्? एतस्य समाधानमपि मया दातव्यम् आसीत्, तस्मात् कारणात् एव एतत् सर्वं विस्तारेण उक्तम् अत्र मया. तर्हि अत्र अनाम् इत्यपि एकं पदमस्ति सूत्रे, तत्पदं किं सूचयति? नाम इति अस्ति, नमति इत्यस्य स्थाने नाम अस्ति चेत् एतस्य सूत्रस्य प्रसक्तिः नास्ति. तथैव अन्यत् वार्तिकमागत्य वदति न तु नाम इत्येव, किन्तु नगर्यः नगरी नगर्यः नगर्यः तथैव अन्यतिकमस्ति नवति नवती नगर्यः. तेषु स्थाने अपि तादृशेषु स्थानेषु अपि एतस्य सूत्रस्य प्रसक्तिः नास्ति इति. किन्तु अत्र अनाम् इत्यनेन एतस्य अपवादसूत्रस्य एव अनन्तरम् अपवादं कृतम् अत्र. स्पष्टं? तर्हि एतत् सर्वं
हाँ प्रश्न वा। न न न तादृशमेव अत्र अपि अप्रशान् हाँ, तर्हि अत्र आगन्तव्यम् अस्माभिः। अत्र किं भवति, अप्रशान् इति किमपि पदमस्ति, प्रशान् इति पदं यत्र अस्ति तस्मिन् प्रसङ्गे न छवि इत्यस्य प्रसक्तिः नास्ति इत्येव अवगन्तव्यम्। प्रशान् इत्युक्ते किं, तत्र किं भवति इति अन्यः प्रश्नः, तस्य विषये इदानीं चिन्ता मास्तु। तर्हि किं भवति, अत्र नः पदस्य रु भवति, अम्परे छवि संहितायाम् इति सूत्रमस्ति। किं कुर्मः, प्रारम्भे उदाहरणं द्रक्ष्यामः, सूत्रे कानि पदानि सन्ति एतत् स्पष्टमस्ति, अनुवृत्तिसहितसूत्रं किं भवति एतदपि स्पष्टं, परन्तु सूत्रस्य कार्यं किम् इति अवगन्तव्यं चेत् आरम्भे एकम् उदाहरणं द्रक्ष्यामः। पश्यामः किमस्ति उदाहरणम् अस्माकं पुस्तके, अर्थकामान् तु, प्रथमम् उदाहरणम् अस्ति वा पुस्तके, अर्थकामान् तु इति गीतायाम् अस्ति वा, एतत् पञ्चमश्लोकः द्वितीयोऽध्यायस्य कः श्लोकः, जयशङ्कर महोदय, जयकृष्ण महोदय, स्मरति वा? न, न स्मरति। स्मरन्तु, स्मरतु तर्हि। वदतु गुरुमहोदय। अस्माकं तु विशिष्टाय तान्निबोध द्विजोत्तम नानकामयि मम संयस्य तत्र नास्ति नास्ति महानुभावान् श्रेयो भोक्तुं भोक्ष्यंहलोके कामास्तु गुरुनिहैव भुञ्जीय भोगान् रुधिर प्रदिक्तान्। बहु उत्तमं, बहु उत्तमम्। गुरुन हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीय भोगान् रुधिर प्रदिग्धान्। अत्र हत्वार्थकामांस्तु, अर्थकामांस्तु न तु अर्थकामान्, क्षम्यताम्, हत्वा अर्थकामान् तु इति श्लोकः, हत्वार्थकामांस्तु इति एकमेव पदं द्रक्ष्यते दृश्यते तत्र, हत्वा अर्थकामान्तु इति पदच्छेदः। तर्हि अर्थकामान्तु इति दत्तमस्ति द्वितीयोऽध्यायस्य पञ्चमः श्लोकः खलु। हा, तर्हि श्लोके किं दत्तमस्ति, रिवर्स् इञ्जिनियरिङ्ग् कुर्मः एकवारम्। अर्थकामांस्तु इति किं लिखितमस्ति श्लोके, एतादृशमस्ति वा? न, चन्द्रबिन्दु नास्ति महोदय। किमस्ति तर्हि, अनुस्वर एव, एतादृशम्, अर्थकामांस्तु एतादृशं नास्ति। तर्हि द्वे अपि रूपे समीचीने, कथम् इति द्रक्ष्यामः। तर्हि अस्माकं पुस्तके तु एतदेव रूपं दत्तमस्ति इति भवन्तः वदन्ति खलु, अर्थकामास्तु इति। गीताश्लोके तादृशम् अस्ति, परन्तु अत्र गीताप्रवेशपुस्तके द्वे रूपे अपि अत्रैव सत्यं सत्यं। तर्हि अत्र प्रक्रिया का भवति इति द्रक्ष्यामः। अत्र नकारः अस्ति पदस्य अन्ते, पदस्य नः, पदस्य नः, अम्परे छवि, अप्रशान् इत्यस्य चिन्ता न करणीया, एतत् स्पष्टम्, अप्रशान् इत्यस्य चिन्ता मास्तु, एतत् स्पष्टमस्ति खलु। संहितायाम् इत्यस्यपि अर्थः वयं जानीमः। तर्हि कानि पदानि अवशिष्टानि, नः पदस्य रु, अम्परे छवि इत्येतानि पदानि, छवि, नः, एते पदे सूत्रे स्तः, पदस्य रु, अम्परे एतस्य अनुवृत्तिः, पदस्य इत्यस्यपि चिन्ता मास्तु, पदस्य अन्ते इत्येव तस्य अर्थः, पदस्य अन्तिमस्य नकारस्य इत्येव तस्य अर्थः। तत्रापि परिभाषासूत्राणि आगत्य कार्यं कुर्वन्ति,
तस्य विषयेपि पूर्वं वयं चर्चितवन्तः. अधुना इदानीं तु पदस्य इत्यनेन पदस्य अन्त्ये यः नकारः तस्य इत्येव सूचितः इति अवगच्छन्तु. तर्हि कः अर्थः नः इत्यस्य का विभक्तिः? षष्टि विभक्ति. बहु उत्तमं. यदा युबि महोदयेन उक्तं नः स्थाने, तर्हि येन किं किं सूचितं भवति? नः स्थाने, पदस्य अन्त्यस्य नः स्थाने छवि इत्यस्य का विभक्तिः? उत्तमं. तर्हि युबि महोदय वदतु, छौ इत्यस्य सप्तमी भवति चेत् प्रथमाविभक्तिरूपं किम्? छौ. तर्हि छौ प्रत्याहारे के वर्णाः अन्तर्भूताः? तर्हि अत्र पश्यतु, छ इत्यत्र आरभ्य वपर्यन्तम्. सो द्वितीयवर्ण छठ, अत्र ख फ प्रारम्भे आगच्छति सूत्रे, ख फ तेषां वर्ण तान् विहाय छठ थ तव्य, छठ थ अनन्तरं चटतौ. तर्हि एते षड् वर्णाः, स्पष्टं? छठ थ चट त. युबी महोदय सिक्सर. अत्र अहं पूर्णत्वेन लिखितवान्, किन्तु व्यञ्जनानाम् एव परिगणना अत्र, न तु यथा लिखितं तत्र. तद्विषये तु स्पष्टः खलु? तर्हि छठ थ चट त, छ प्रत्याहारे एते एतानि व्यञ्जनानि अन्तर्भूतानि. छवि इत्यनेन किं सूचितं सप्तमी विभक्त्यन्तं रूपं? तस्य परे कार्यं भवति, पूर्वकार्यं. पूर्वकार्यं. छ प्रत्याहारे ये वर्णाः अन्तर्भूताः तेषु कोऽपि अन्यतमः वर्णः परपदस्य आरम्भे भवति. उदाहरणार्थम् अत्र तु इति अस्ति, तु इत्यत्र के वर्णाः आरम्भे, कः वर्णः? शैलजा महोदय, अन्म्यूट् कृत्वा वदतु कृपया. तु इति पदमस्ति अत्र, तस्य प्रथमवर्णः कः? तकारः. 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 तर्हि तकारः छ प्रत्याहारे अन्तर्भूतः. तर्हि छवि इत्यस्य प्रसक्तिः अत्र, छवि इति एतस्य सूत्रस्य प्रसक्तिः भवति. नः अन्तिमः वर्णः नकारः, नकारस्य स्थाने छवि. तर्हि अत्र अम् इति दत्तमस्ति, शैलजा महोदय वदतु, अम् इत्यत्र के वर्णाः? अम् इति प्रत्याहारः. चित्रं दर्शयामि वा? अस्तु महोदय. सर्वे स्वराः सर्वे एवं गयो छायवर लण् यमङ्गणनं अनुस्वाराः अन्तस्थाः अनुस्वाराः. सर्वे स्वराः अन्तस्थाः अन्तस्थाः अनुस्वाराः. तथैव रकारः अपि अस्ति, यः उष्माणः. उष्माणः. तर्हि स्वराः वदतु. स्वराः अन्तस्थाः, उष्माणः, अनुस्वाराः च. अनुनासिकव्यञ्जनानि. अनुनासिकव्यञ्जनानि. अनुस्वार इति न खलु? अनुस्वार. अनुनासिकव्यञ्जनानि महोदय. अनुनासिकव्यञ्जनानि. कति सन्ति अनुनासिकव्यञ्जनानि? चत्वारि. चत्वारि वा?
पञ्च पञ्च यद्यपि पञ्च वर्गाः सन्ति प्रत्येके वर्गे एकः अनुनासिकवर्णः तर्हि आहत्य पञ्च अनुनासिकव्यञ्जनानि ह य व र ल सर्वे स्वराः अम् प्रत्याहारे तर्हि अत्र किं दत्तमस्ति अम् परे छवि महोदय क्षम्यताम् उष्माणः अपि अम् प्रत्याहारे अस्ति वा सर्वेन एकमेव अस्ति अत्र रेफ एव अस्तु ह य व ल इति अन्तस्थाः अपि अत्र अन्तर्भूतः अस्ति सर्वे उष्माणः इति न अस्तु अस्तु हा तर्हि अम् परे छवि इत्येव किम् अत्र रु इत्युक्ते किं महोदय रेफः हा रु इत्युक्ते रु इति अस्य विभक्तिः का द्रक्ष्यामः तस्मात् अम् परे इति किम् अस्ति इति चिन्तयामः अम् परे छवि इति दत्तमस्ति तत्र अम् इत्यत्र के के सन्ति इति भवती महोदया उक्तवती इदानीमेव सर्वे स्वराः ह य व र ल तथैव वर्गीय अनुनासिकव्यञ्जनानि अनुनासिकव्यञ्जनानि अनुनासिकव्यञ्जन JK Mahodaya, you are in the, since you have the video, you can show action. श्रूयते वा इदानीं क्षम्यतां क्षम्यतां दूरवाण्यां कोऽपि सम्पर्कं कृतवान् तस्मात् कारणात् अत्र सम्पर्कः त्रुटितः अभवत् तर्हि अग्रे सरेम अत्र अहं किम् उक्तवान् अम् प्रत्याहारे एते वर्णाः अन्तर्भूताः इति महोदयया उक्तम् अम् परे छवि इति दत्तमस्ति सूत्रे तेन किं भवति अत्र कीदृशः छौ प्रत्याहारः तर्हि यत्र छौ प्रत्याहारस्य अनन्तरम् अम् प्रत्याहारस्य कोऽपि वर्णः आगच्छति तादृशः छौ इति इत्यस्य अर्थः इत्युक्ते अत्र तु इत्यत्र के वर्णः तकारः उकारः एतादृशमस्ति तर्हि तकारः छौ प्रत्याहारे अस्ति तस्मात् परः उकारः अस्ति सः उकारः अम् प्रत्याहारे अस्ति तस्मात् कारणात् अत्र अम् परे छवि इति भवितुमर्हति एतादृशी स्थितिः अस्ति
स्पष्टं वा? अन्यत् वारं वदतु महोदय, पुनरेकवारं वदामि. अस्तु अस्तु. अत्र अन्यत् उदाहरणं यदि द्रक्ष्यामः चेत् यत्र एतस्य प्रसक्तिः नास्ति तत् प्रायः स्पष्टं भवेत्. रामान् त्वां किमपि करोतु पश्यतु इति द्रक्ष्यामः. एतद् वाक्यमस्ति रामान् त्वामिति न, त्वं पश्यतु, त्वं पश्यतु. अत्रापि अस्ति, न न न अत्रापि न भवितुमर्हति रामान्. तर्हि अत्र के वर्णाः सन्ति अं प्रत्यारये? उदाहरणमहं चिन्तयन् अस्मि यत्र एतेषां वर्णानाम् अनन्तरं च छठ चटत इति वर्णः छ प्रत्याहारे अन्तर्भूता, एतत्तु स्पष्टं. तस्य वर्णस्य अनन्तरम् अं प्रत्याहारस्य वर्णः भवति चेदेव अं परे छवि. एतस्य एते ये वर्णाः सन्ति तस्य वर्णस्य परं यदि अं प्रत्याहारस्य वर्णः न भवति चेत् एतस्य सूत्रस्य प्रसक्तिः नास्ति इति अर्थः. तादृशम् उदाहरणं महोदय, पूर्वस्य उदाहरणमेव किञ्चित् विवरणं करोतु महोदय. अर्थकामान्तु एतस्यैव सत्यं, तदेव कुर्मः. अत्र किं भवति अत्र इति न पक्ष्यामः. प्रथमस्य पदस्य अन्तिमः वर्णः नकारः, नः नः परे इति सत्यं. तर्हि छवि तकारे इत्यस्य स्थाने छवि इति वक्तुं शक्नुमः. छवि इत्युक्ते तकारे परे, छवि परे तकारे परे, स्पष्टम्. अत्र तु तकारः अस्ति, स तकारः छ प्रत्याहारे अस्ति, एतदपि स्पष्टम्. स्पष्टं नास्ति वा एतदपि? स्पष्टमस्ति महोदय. छवि इत्युक्ते अत्र छ प्रत्याहारस्य कोऽपि वर्णः भवेत् तद् यथा इको यणचि, तदपि अस्माभिः द्रष्टमस्ति खलु. तर्हि अत्र छ प्रत्याहारे तकारः अस्ति, छवि परे, अत्र तकारे परे, तकारे परे इत्युक्ते छवि परे, समानमेव. अत्र तकारे परे यस्मात् परम् उकारः अस्ति, अत्र तकारे परे सः तकारः उकार परतकारः, उकार पर तकारः. तादृशं शब्दः नास्ति, तर्हि अत्र प्रतिपादनार्थम् अहं तादृशम् उक्तमस्मि. उकारपरतकारः इत्युक्ते अत्र तकारस्य परम् उकारः अस्ति, अस्ति वा नास्ति? तकारस्य परं कीदृशः तकारः एषः? उकारपरतकारः, तकारात् परम् उकारः अस्ति. पूर्वं वा परम्? तकारस्य परम् उकारः अस्ति इत्येव चिन्तयतु. एतस्य तकारस्य परे उकारः अस्ति, उकार एतस्य परम् अस्ति. कथं लिखामः तर्हि उकारपर इति न लिखामः? उकारपूर्ववर्तिनः एतादृशं, पूर्ववर्तिनः, उकारपूर्ववर्ति तकारः, पूर्ववर्ति तकारः. एतत् प्रायः स्पष्टं भवेत्.
अत्र एकवारं चिन्तयतु एषः तकारः कीदृशः उदाहरणार्थम् अत्र तु इति चिन्तयतु तो इति चिन्तयतु द्वयोः स्थाने तथैव त्व इति अपि चिन्तयतु त्वम् अत्र एतेषु पदेषु तकारः अस्ति वा नास्ति सर्वत्र अस्ति अत्र तकारः अस्ति अत्रापि तकारः अस्ति अत्रापि तकारः अस्ति तेषु कः भेदः प्रथमम् अनन्तरं अकारः अस्ति उकारः अस्ति अनन्तरम् ओकारः अस्ति हा तर्हि अत्र एतस्य तकारस्य पूर्वं परं कः वर्णः उकारः तर्हि उकारः अस्ति चेत् उकारस्य पूर्ववर्ती कः वर्णः अत्र तकारः तर्हि एषः तकारः उकारपूर्ववर्ती तकारः स्पष्टम् एषः तकारः एषः तकारः पूर्ववर्ती तकारः एषः तकारः न पूर्ववर्ती तकारः एतादृशं विभजनं कर्तुं शक्नुमः स्पष्टम् अत्र पू इति दीर्घ भवेत् तर्हि अत्र अहं किं लिखितवान् उकारपूर्ववर्ती तकारे परे अत्र यः एषः तकारः उकारपूर्ववर्ती तकारः उकारस्य पूर्वं वर्तते उकारस्य पूर्वं वर्तते यः तकारः तस्मात् कारणात् उकारपूर्ववर्ती तकारः तादृशः तकारः परे भवति चेत् तर्हि एषः उकारः कुत्र अन्तर्भूतः अम् प्रत्याहारे स्वरः अस्ति हा तर्हि अत्र अहं लिखामि अम् परे छवि कीदृशः छौ अम् पूर्ववर्ती छौ अम् पूर्ववर्ती छौ यदि सामान्यरूपं निर्मामः चेत् एतादृशं वक्तुं शक्नुमः अम् पूर्ववर्ती छौ एषः तकारः अम् पूर्ववर्ती छौ अस्ति वा तु इति एतस्मिन् पदे यः तकारः सः तकारः अम् पूर्ववर्ती छौ प्रत्याहारे अस्ति वा नास्ति अस्ति किमर्थं तर्हि उकारः अम् प्रत्याहारे तकारः छौ प्रत्याहारे तस्मात् कारणात् एषः तकारः अम् पूर्ववर्ती छौ प्रत्याहारे अस्ति तथैव अत्रापि ओकारवकार अस्ति अहं तादृशम् उदाहरणं चिन्तयस्य प्रयत्नं कृतवान् यत्र अम् प्रत्याहारस्य वर्णः तकारस्य परं नास्ति इति तकारात् परं नास्ति इति किन्तु क्लेशः भवति तत्र प्रायः तर्हि अस्य अर्थः तु स्पष्टः खलु अम् पूर्ववर्ती छौ उकारपूर्ववर्ती तकारः तदेव उक्तमस्ति अन्ततो गत्वा किं भवति अत्र अर्थः तु प्रायः सुलभतया वक्तुं शक्नुमः प्रथमस्य पदस्य अन्ते नकारः तत्तु स्पष्टं परपदस्य प्रथमवर्णः छ प्रत्याहारस्य कश्चन वर्णः छ प्रत्याहारे छटत चटत तस्मात् परम् अम् प्रत्याहारस्य कोऽपि वर्णः भवेत् तदेव निमित्तानि त्रीणि सन्ति अत्र त्रीणि निमित्तानि कानि तानि प्रथमवर्णस्य नकारः अन्तम् अन्तः निमित्तानि त्रीणि कानि तानि प्रथमपदस्य अन्तिमः वर्णः नकारः स्पष्टम् यथा अत्र दत्तमस्ति द्वितीयं निमित्तं किम् परपदस्य पूर्वपदस्य लिखामि क्षम्यतां पूर्वपदस्य उत्तरपदस्य परपदस्य
पूर्वपदस्य अत्र उत्तरपदस्य परपदस्य प्रथमः छौ वर्णः छौ प्रत्याहारे अन्तर्भूतः उत्तमं प्रत्याहारे अन्तर्भूतः स्पष्टम् अनन्तरम् अम् पूर्ववर्ती छौ एतस्य छवः परम् अम् प्रत्याहारस्य वर्णः प्रत्याहारे अन्तर्भूतवर्णे तत्रापि समीचीनं स्पष्टतया प्रत्याहारे अन्तर्भूतः वर्णः एतस्य एतस्मात् न तु एतस्य एतस्मात् छवः इति पञ्चमी विभक्तिः तकारः छव प्रत्याहारे अन्तर्भूतः तस्मात् परम् उकारः सः अम् प्रत्याहारे अन्तर्भूतवर्णः स्पष्टं वा त्रीणि निमित्तानि पुनरेकवारं वदामि पूर्वपदस्य अन्तिमः वर्णः नकारः स्पष्टं टिक् मार्क् परपदस्य प्रथमः वर्णः छव प्रत्याहारे अन्तर्भूतः तकारः छव प्रत्याहारे अन्तर्भूतः एतदपि सत्यं तदनन्तरम् एतस्मात् छवः इत्युक्ते तकारात् परम् अम् प्रत्याहारे अन्तर्भूतवर्णः अत्र अस्ति उकारः एषः उकारः अम् प्रत्याहारे अन्तर्भूतः स्पष्टम् तस्मात् कारणात् एतस्य सूत्रस्य प्रसक्तिः नः पदस्य अम् परे छवि रु आदेशः रु आदेश इत्युक्ते किं तत् तत्तु द्रक्ष्यामः परन्तु एतावत्पर्यन्तं निमित्तानि तु स्पष्टानि वा कार्यम् इति कार्यं किम् अस्ति इति अन्यत् प्रश्नः अन्यः प्रश्नः परन्तु निमित्तानि त्रीणि निमित्तानि कानि सन्ति तस्य विषये कोऽपि प्रश्नः सर्वं स्पष्टम् तर्हि अग्रे सरेम तर्हि अत्र कार्यं किमस्ति रु आदेशः इत्येव रु आदेशः रु इत्यस्य का विभक्तिः रुः इति भवति उकारस्य अत्र लोपः अभवत् रु न न रुः नास्ति रु इति अस्ति रु इत्येव एकवारं अत्र रु एव आदेशः तर्हि रु इत्यत्र किं भवति रु इति आदेशः प्रथमाविभक्तिः अत्र इत्संज्ञा भवति कस्य इत्संज्ञा भवति अत्र रु इति प्रायः एतादृशं लेखनीयं रु इति भवेत् अनुस्वारस्य उकारस्य लोपः रु इति आदेशः अस्ति तर्हि अत्र किं भवति किमस्ति सूत्रम् उपदेशे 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 अच अच उपदेशे जनुनासिक इत्येव वा तत्र अवग्रहचिह्नान्यत्रापि अस्ति उपदेशे तत् तावदेव उपदेशे अच् अनुनासिकः उपदेशे अच् अनुनासिकः अत्र रु इति आदेशः उपदेशे आदेशाः अपि अन्तर्भूताः न तु केवलं धातवः आगमाः आदेशाः धातवः प्रत्ययाः सर्वे अत्र अन्तर्भूताः उपदेशे इत्यत्र न तु केवलं धातवः अत्र रु इति आदेशः तत्र अच् अस्ति वा अनुनासिक अच् कः अनुनासिक अच् किम् अस्ति अत्र उकार उपदेशे अच् अनुनासिकः
अस्ति चेत् तस्य इत्संज्ञा अनुनासिक अच् उपदेशे अस्ति चेत् तस्य इत्संज्ञा तस्य इत्संज्ञकस्य अन्ततो गत्वा लोपः सः भिन्नः विषयः तर्हि अत्र के वर्णाः सन्ति रकारः अनन्तरं एतदस्ति खलु अत्र तर्हि एतद् अनुनासिक अच् तस्य इत्संज्ञा भूत्वा तस्य लोपः भूत्वा लोपं भूत्वा किम् अवशिष्यते रेफ एव तर्हि आदेशः कस्य भवति अत्र रकारस्य आदेशः स्पष्टं वा एतद् विस्तारेण उक्तमस्ति अद्यतनकक्षायाम् अहं किमर्थम् इत्युक्ते एषः एव विषयः अग्रे गत्वा विसर्गसन्धिं यदा पठिष्यामः तदागच्छति रु इति किं तस्य किं कार्यं यथा बहिर्गच्छति गुरुर्ब्रह्मा तत्र यः रेफः अस्ति सः रु एव गुरुर्ब्रह्मा इति वदामः खलु गुरुः ब्रह्मा गुरुर्ब्रह्मा तत्र रेफः अस्ति किमर्थं रेफः सः कः रेफः इति प्रश्नाः उदेति तत्र प्रश्न उदेति तस्य तस्य समाधानं पूर्वमेव प्राप्स्येत् इति चिन्तयित्वा रुः इति किम् इति अस्माभिः चर्चितमस्ति इदानीं स्पष्टम् तर्हि अत्र कस्य आदेशः र इत्यस्य आदेशः एतावत्पर्यन्तं स्पष्टं तर्हि अग्रे किं भवति इत्युक्ते अत्र अग्रे सूत्रद्वयमस्ति तान् दृष्ट्वा अत्र समापयामः रु आदेशः अन्ततो गत्वा र एव अवशिष्यते अत्र सूत्राणि सूत्रद्वयमस्ति अत्रानुनासिक पूर्वस्य तु वा इति एकं सूत्रं सङ्ख्या अस्ति अष्टमोऽध्यायस्य तृतीयपादस्य द्वितीयसूत्रः अस्य अत्र अनुवृत्तिसहितसूत्रमपि समानमेव अस्ति तत्र कोऽपि विशेषभेदः नास्ति संहितायाम् इत्येव तथैव अन्यत् सूत्रमस्ति अनुनासिकात् परोनुस्वारः परोनुस्वारः एतस्य संख्या अस्ति 834 सूत्रस्य कार्यं किमपि क्लेशकरः नास्ति परन्तु सूत्राणि कानि एतस्य एकवारम् अवगमनं भवेत् चेत् उत्तमम् इति चिन्तयित्वा उक्तमस्मि अत्रापि अनुवृत्तिसहितसूत्रमस्ति अनुनासिकात् क्षम्यताम् अनुनासिकात् रोः पूर्वस्मात् परः अनुस्वारः संहितायाम् इति महोदय अनुनासिकात् वा अनुनासिकात् अनुनासिकात् उपरि अपि आमां सत्यं सत्यं तत्रापि अनुनासिकात् अनुनासिकात् परोनुस्वारः अत्रानुनासिकः पूर्वस्य तु वा अनुनासिकात् परोनुस्वारः अत्रानुनासिकः पूर्वस्य तु वा संहितायाम् अनुनासिकात् रोः पूर्वस्मात् परः अनुस्वारः संहितायाम् एते द्वे सूत्रे तर्हि तस्य कः अर्थः इत्येव वदामि तत्र तत्रापि चर्चा भवितुम् अर्हति परन्तु तत्र विशेषः किमपि नास्ति किं वदति एषः सूत्रः पूर्वस्य अनुनासिकः भवति कस्य रकारस्य अत्र रकारस्य अनुनासिकः भवति तत्र रः इति सूत्रे अनुवृत्तिस् अनुनासिकः पूर्वस्य तु वा इति ऋत्वप्रकरणे अस्ति प्रायः अन्यत् किमपि पदम् आगच्छेत् अत्र तर्हि अर्थः किं भवति इति वदामि अत्र अस्माकम् उदाहरणं किमस्ति
उदाहरणं किमस्ति एकवारं वदतु अर्थकामान् तु इति उदाहरणम् एषः तकारः उकारः पूर्ववर्ती तकारः अम्परे छवि एषः पदस्य अन्त्ये नकारः तर्हि अत्र किं भवति अर्थ कामार् तु इति भवति आरम्भे एतत् स्पष्टम् एतावत् पर्यन्तं यत् चर्चितम् अस्माभिः तेन एतेन सूत्रेण किं भवति अनुनासिकपूर्वस्य इत्युक्ते रकारात् पूर्वं यः स्वरः अस्ति सः अनुनासिकः भवति रकारात् पूर्वं यः स्वरः सः स्वरः अनुनासिकत्वं प्राप्नोति स्वरः वा वर्णः वा व्यञ्जनं वा परन्तु प्रायः अत्र स्वरः एव भवति सूत्रे तु स्वरः वा व्यञ्जनं वा उक्तं नास्ति प्रायशः सर्वत्र रकारात् पूर्वं स्वरः एव वर्तते तर्हि किं भवति अर्थ का मान् तु स्पष्टम् अन्यस्मिन् पक्षे द्वितीयेन सूत्रेण किं भवति सकारः कुत्र अस्ति अनन्तरम् आगच्छति एतेन सूत्रेण किं भवत् रु इत्यस्य रकारस्य एव आदेशः क्षम्यतां तत्र अनुनासिकस्य आगमनः भवति वा तत्र रकारस्य पूर्वं मकारस्य उपरि अनुनासिकः तत्र आगम एव सत्यं सत्यं किन्तु अत्र किमपि भ्रमः नास्ति एतस्मात् पूर्वमेव उक्तमस्ति तस्मात् कारणात् टकितो इत्यस्य किमपि आवश्यकता नास्ति यदि कुत्र स्थापनीय इति प्रश्नः उदेति चेत् तत्र आद्यन्तौ टकितौ इत्यनेन सूत्रेण स्पष्टता भवति परन्तु अत्र तु साक्षात् तस्य पूर्वमेव उक्तमस्ति पूर्वस्य अनुनासिकत्वं भवतु इति स्पष्टम् तर्हि अत्र अनन्तरं किं भवति द्वितीयेन सूत्रेण अनुनासिकात् रोः तर्हि अनुनासिकात् अनुस्वार अनुनासिकः क्षम्यताम् अत्र न तु अनुस्वारः क्षम्यताम् अत्र एतेन सूत्रेण किं उक्तम् अनुनासिकः सूत्रं किं वदति अनुनासिकः न तु अनुस्वारः अनुनासिकः पूर्वस्य रकारात् पूर्वस्य स्वरस्य अनुनासिक आदेशः भवति आगमः नास्ति स्पष्टं वा अत्र के वर्णाः सन्ति अर्थकामार् इत्यत्र चिन्तयतु एकवारम् अर्थ का म आ र तु यथा पूर्वं रकारात् पूर्वं कः वर्णः आकारः तस्य अनुनासिकरूपम् आदेशत्वेन आगच्छति तस्य स्थाने एव अनुनासिकचिह्न अनुनासिक इति भिन्नः वर्णः नास्ति यथा अनुस्वारः इति वर्णः अस्ति अयोगवाहः इति अस्माभिः पठितः खलु अनुस्वारः विसर्गः एते साक्षात् वर्णाः सन्ति किन्तु अनुनासिक आकारः इति आकारस्य एव एकः भेदः अकारस्य ये अष्टादशभेदाः सन्ति तेषु अनुनासिक आकारः इति एकः भेदः एषः विषयः स्पष्टः वा अकारस्य अष्टादशभेदाः सन्ति तेषु
अनुनासिक आकारः इति अन्यतमः एकः भेदः। अनुस्वारः इति स्वतन्त्रः वर्णः। तर्हि अत्र किम् अभवत्? आकारस्य स्थाने एव अनुनासिक आकारादेशः अभवत्। आगमः नास्ति, यथा गुरुमहोदय पूर्वम् उक्तवान् तथा नास्ति अत्र। अत्र आगमः नास्ति, आदेशः एव। अन्यस्मिन् पक्षे अनुनासिकात्रोः पूर्वस्मात् परः अनुस्वारः, अत्र भवति आगमः। एतत् किं वदति? अन्यस्मिन् पक्षे अत्र अर्थकामा अर्थकाम आ अनन्तरम् अनुस्वारः, अत्र अनुस्वारः भिन्नतया न लेखितुं शक्नोमि, तथा अत्रैव स्थापयामि। अनन्तरं र अनन्तरं तु। स्पष्टम्? अत्र किम् अभवत्? एतस्मिन् पक्षे किम् अभवत्? अत्र आकार यथा पूर्वं तथा एव तिष्ठति। आकाररकारयोः मध्ये अन्यः वर्णः आगतः, सः कः वर्णः? अनुस्वारः। तर्हि तस्य आगमः अभवत्, अत्र आदेशः अभवत्, अत्र आगमः अभवत्। स्पष्टम्? तर्हि अनन्तरं किं भवति? अत्र द्वितीयपक्षे अर्थ कामान् तु इति अन्यस्मिन् पक्षे, अनन्तरम् एतस्य रेफस्य एव रकारस्य एव सकारः भवति। अन्यत् सूत्रमस्ति तद् यदा वयं विसर्गसन्धि पठामः अग्रिमायां कक्षां, तदा विस्तारेण वदामि, वक्ष्यामि। तर्हि अत्र किं भवति रूपम्? अर्थ कामान् तु, अत्र अर्थ तेनैव सूत्रेण अत्रापि रकारस्य सकारः भवति। स्पष्टम्? एतत्तु अत्रापि अभवत्, विसर्गस्य स्थाने रेफ आगच्छति, रेफस्य स्थाने सकारः आगच्छति, सकारस्य स्थाने षकारः अभवत्, एतत् इत्यत्रापि सा एव प्रक्रिया। तेनैव अत्र रकारस्य स्थाने सकारः भवति, अन्ततो गत्वा अर्थ कामान् स्तु, नो चेत् अर्थ कामान् स्तु इति रूपाणि। स्पष्टम्? तर्हि अत्र सूत्राणि त्रीणि एव। नश्चव्य प्रशान् किं वदति? नः पदस्य रु आदेश अम्परे छवि, संहितायां प्रशान् पदं नास्ति चेत्। अनन्तरं का प्रक्रिया? यस्य नकारस्य रकारः अरकारादेशः भवति, तस्मात् पूर्वं यः वर्णः अस्ति तस्य एकस्मिन् पक्षे अनुनासिकत्वम्, अपरिस्मिन् पक्षे रकारात् पूर्वम् अनुस्वारादेशः, अनुस्वार आगमः, अनुस्वारस्य आगमः। एतदेव प्रक्रिया, तु सुलभा एव अन्ततो गत्वा, तत्र कोऽपि क्लेशः न भवेत्। पुनरेकवारं वदामि, अत्र प्रक्रिया किं भवति? अर्थकामान् तु, अत्र त्रीणि निमित्तानि, पूर्वपदस्य अन्तिमे नकारः, परपदस्य प्रथमवर्णः छव प्रत्याहारस्य अन्यतमः वर्णः, तस्मात् छवः परम् अम् प्रत्याहारस्य कोऽपि वर्णः। अत्र तकारः छव प्रत्याहारे अन्तर्भूतः, उकारः अम् प्रत्याहारे अन्तर्भूतः। तर्हि अत्र त्रीणि निमित्तानि अपि सन्ति, तस्मात् कारणात् एतस्य सूत्रस्य प्रसक्तिः। एतेन सूत्रेण कार्यं किं भवति? तर्हि रु आदेशः, अत्र रकार एव अवशिष्यते, तर्हि नकारस्य स्थाने रकारस्य आदेशः। एतावत्पर्यन्तम् एतेन सूत्रेण एतत् कार्यम् अभवत्। तदनन्तरम् एतस्मात् रकारात् पूर्वं कार्यद्वयं भवितुम् अर्हति विकल्पेन। विकल्पेन इत्युक्ते तत्र पक्षद्वयम्। एकस्मिन् पक्षे रकारात् पूर्वं यः स्वरः तस्य अनुनासिकत्वं, द्वितीये पक्षे रकारात् पूर्वं साक्षात् अनुस्वारस्य आगमः। तद्भूत्वा तदनन्तरं रकारस्य स्थाने सकारः भवति, तत्र कोऽपि विशेषकार्यं नास्ति। अन्ततो गत्वा अर्थकामान्स्तु, अर्थकामान्स्तु
इति रूपद्वयम्। स्पष्टं वा? प्रायः अत्र चर्चा गभीरा जाता इति मन्ये। तादृशम् अनन्तरं किमपि नास्ति, एतस्य एव सूत्रस्य विषये प्रायः एतादृशी चर्चा। पुनरेकवारम् अग्रिमायां कक्षायामपि द्रष्टुं शक्नुमः। तर्हि गृहपाठरूपेण कुर्वन्तु, तर्हि सूत्रम् अनुसृत्य चिन्तनं भवतु। उदाहरण तत्र अभ्यासाः तु सुलभा एव, परन्तु अत्र कीदृशं कार्यं भवत् अभवत् इत्यस्य विषये चिन्तनं चिन्ता आवश्यकी। स्पष्टं? प्रक्रिया विषये कोऽपि प्रश्नः? न, न। नास्ति वा? अस्तु, तर्हि अत्र स्थगयामः। अभ्यन्तरे अन्ये के आगतवन्तः? सुनीता महोदय आगतवती प्रायः। अस्तु अस्तु, अस्तु अस्तु, तर्हि मुद्रणं कृतवान्, प्रेषयामि वाट्सप् मध्ये, रेकार्डिङ्ग् अस्ति, प्रेषयामि। युबि महोदय, कोऽपि प्रश्नः? स्पष्टमस्ति वा? अत्र प्रायः भ्रमजनकः विषयः। No, it's very clear. स्पष्टमस्ति खलु? एकदम्। तर्हि पुनरेकवारं पश्यन्तु मुद्रणं, तथैव अग्रिमायां कक्षायां तस्य पुनरावलोकनमपि कुर्मः। एतस्य अग्रे यदा विसर्गसन्धिविषये पठनं कुर्मः तत्र बहु साहाय्यं भवति अपि तत्रापि। तर्हि स्थगयामः। कः करोति अन्तिमा प्रार्थना? जयकृष्णमहोदय। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। तर्हि अत्र रेकार्डिङ्ग्